ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे नवसप्ततितमः पाठः अथवा ऊनाशीतितमः पाठः गतपाठः प्रवृत्तः। तत्र सखी इति दीर्घ ईकारान्तशब्दमादाय अस्माभिः कश्चन विचारः कृतः। तत्र सखायमिच्छति सखीयति इति एवं रीत्या सखीय इति नामधातोः अस्माभिः क्विप् प्रत्ययः कर्तृर्थे कृतः। अल्लोपयलोपौ अर्थात् अतोलोपः लोपो व्योर्वलित्यनेन क्रमशः अल्लोपः यलोपश्च विहितः। ततः अल्लोपस्य स्थानिवत्वात् यणि प्राप्ते क्वौलुप्तन्नस्थानिवत् इति वार्तिकञ्च तत्र पठितम्। क्वौलुप्तं नाम क्विप्रत्ययः यदि परतः लुप्तः भवति तर्हि नाम क्विप्रत्यये परतः यल्लुप्तं भवति तत् स्थानिवद्भावं न प्राप्नोति, अर्थात् लोपादेशः स्थानिवद्भावं नैव प्राप्नोति इति। किञ्च तत्र पठितम् एकदेशविकृतस्य अनन्यतया अनङ्नित्वे नाम दीर्घ ईकारान्तस्य सखीशब्दस्य यः सखी इति ह्रस्व इकारान्तात् क्यचि सति अस्माकं सविधे लब्धः वर्तते। तत्र सखी इत्यत्र यः इकारः आसीत् तस्य क्यचिच इत्यनेन दीर्घः कृतः अस्माभिः, नैव अकृतसार्वधातुकयोर्दीर्घः इत्यनेन दीर्घः कृतः। सखी इति शब्दः तत्र अस्माकं लब्धः। सखीय इति आसीत्, अल्लोपयलोपयोः अनन्तरं सखी इति लब्धः। तत्र विद्यमानः ईकारः तत्र अस्ति चेदपि तत्र अनङ्गणित्वे भवत एव, अर्थात् सख्युरसम्बुद्धौ नैव अनङ्सौ इत्यनेन अनङ् सख्युरसम्बुद्धौ इत्यनेन च णिदोद्भावः भवत्येव। अतः सखा सखायौ सखायः हे सखीः इत्यादीनि रूपाणि तत्र भवन्ति। ततः उक्तं मूले अमि पूर्वरूपत्वात् यणि प्राप्ते ततः अपि परत्वात् सख्युरसम्बुद्धौ इति प्रवर्तते। सख्युरसम्बुद्धौ इत्यस्य एव प्रवृत्तिः भवति इति। तत्र अतः सखायं सखायौ इति रूपं द्वितीया विभक्तेः एकवचने द्विवचने च भवति। ततश्च शसि यण सख्यः, शसि परतः एरनेकाचः इत्यादिना सूत्रेण यण भवति, सख्यः इति रूपं सिद्धं भवति। तदनन्तरम् अस्माभिः प्रकारान्तरेण विग्रहान्तरमाश्रित्यापि सखिशब्दः साधितः। सः खेन वर्तते इति सखः, तम् इच्छति इति सखीः इति रूपं तत्र साधितम्। अत्र तु मूलतः सखिशब्दः इकारान्तः नास्ति, अतः एकदेशविकृतन्यायः अत्र न प्रवर्तते इति कृत्वा तत्र प्रथमाविभक्तेः एकवचने अथवा सर्वनामस्थानप्रत्यये परतः अनङ् अथवा अनङ् णिद्वद्भावश्च न प्रवर्तते। अतः सखीः, सख्यौ सख्यः इत्यादीनि तत्र रूपाणि भवन्ति इति अस्माभिः दृष्टं। ततः सुखम् इच्छति इति सुखीः, सुतम् इच्छति इति सुतीः इत्यादीनि रूपाणि अपि दृष्टानि। येषाम् अनयोः
रूपयोः सख्यौ सुख्यौ सुत्यौ एतेषां रूपाणां सख्यौ सुख्यौ सुत्यौ इति द्विवचनादौ अस्माभिः विशेषाः दृष्टाः। ततश्च ख्यत्यात् परस्य इति दीर्घस्य ग्रहणात् उकारः नाम तत्र दीर्घः अपि गृहीतः भवति अस्माभिः ख्यत्यात् परस्य इत्यत्र विग्रहः दृष्टः एव, अतः उकारः भवति। अतः पञ्चम्यां षष्ठ्यां च तत्र सख्युः सुख्युः सुत्युः इत्यादीनि रूपाणि भवन्ति। ततश्च लूनम् इच्छति इति लूनिः इति प्रथमाविभक्तेः एकवचने लूनीः इति रूपं साधितं। ततश्च क्षामम् इच्छति इति क्षामीः इति च रूपान्तरम् अस्माभिः साधितं। तत्र लून इति शब्दः क्तप्रत्ययान्तः भवति, ततः क्यचि सति लूनी इति रूपं सिद्धं भवति इति अस्माभिः गतपाठे दृष्टम्। एवमेव क्षामम् इच्छति इति क्षामी, तत्र क्षामी इति यः शब्दः भवति तस्मात् तत्र नाम क्षाम इति शब्दः अपि क्तप्रत्ययान्तः एव भवति, तत्र तकारस्य मकारादेशः भवति, अतः क्षाम इति शब्दः सिद्धः भवति तम् इच्छति इत्यस्मिन् अर्थे क्षामीय। तत्र अल्लोपयलोपविधानानन्तरं क्षामी इति शब्दः अस्माकं सविधे लभ्यते, तस्य प्रथमाविभक्तेः एकवचने क्षामीः इति रूपं भवति। तत्र पञ्चम्यां षष्ठ्यां च विशेषः अग्रे वक्ष्यते, परन्तु एतत् समशब्दः इदानीम् इतोपि अग्रे एकः उच्यमानः वर्तते, तं च वयम् अस्मिन् पाठे पठिष्यामः। गतपाठस्य अन्ते तत्र व्याख्यायाः पङ्क्तयः इत्थम् आसन्: लूञ्छेदने क्तः ल्वादिभ्यः इति नत्वं क्यचि ईत्वम् अङ्यन्तत्वान्न सुलोपः क्षयि क्षये क्तः आदे च उपदेशेषिति इति आत्वं क्षायोमः इति मत्वं क्यजादिपूर्ववत् इति एतावान् भागः अस्माभिः तत्र गतपाठे पठितः। अयं च अजन्तपुल्लिङ्गप्रकरणस्य 79तमः अथवा 79तमः पाठः अस्माकं क्रमे सम्पन्नः। अधुना तावत् प्रकरणस्यास्य अजन्तपुल्लिङ्गप्रकरणस्यास्य 80तमः पाठः तत्र आरब्धः भवति। किम् अग्रे कथयति व्याख्याता इति पश्यामः। कथयति प्रस्तीमीरिति, मूले पश्यन्तु विग्रहः कृतः वर्तते, प्रस्तीमम् इच्छति इति प्रस्तीमिः इति, प्रस्तीमीः इति कथमस्य सिद्धिः भवति कथयति। स्त्यै ष्ट्यै इति धातुद्वयं, स्त्यै इति वा ष्ट्यै इति वा ष्ट्यै इति धातुः स्वीक्रियते चेदपि तस्य धात्वादेः षस्सः इत्यनेन षकारस्य सकारः भवति। निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायेन षकारः एव यदि तत्र न तिष्ठति तर्हि तकारस्य ष्टुत्वमपि न भवति, अतः स्त्यै इत्येव तत्र अवशिष्यते। ष्टुयः स्तु इति यथा अवशिष्यते तद्वत्। कथयति स्त्यै ष्ट्यै शब्दसङ्घातयोः क्तः नाम इति एतद्धातुद्वयं शब्दार्थे सङ्घातार्थे समूहार्थे च तत्र प्रयुज्यते। सम्यक् क्तप्रत्ययः भवति। का स्थितिः जायते? स्त्यै ता, अग्रे कथयति आदे च उपदेशेषिति इत्यनेन आत्वं भवति। स्त्यै इत्यत्र यः ऐ वर्तते वर्णः तस्य स्थाने आत्वं भवति। तर्हि का स्थितिः जायते? स्त्या त इति, स्त्या त इत्यवस्थायां ततः तत्र अग्रे एकं सूत्रम् अस्माभिः पठिष्यते कृदन्तप्रकरणे, प्रस्त्योऽन्यतरस्याम् इति मः। सम्यक् एतेन सूत्रेण क्तप्रत्ययस्य यः तकारः वर्तते तस्य स्थाने
म इति आदेशः भवति, मकारः म इति व्यञ्जनं भवति, तकारोत्तरवर्ती अकारस्तु तथैव तिष्ठति। अतः तत्र स्त्या म इति स्थितिः जायते। ततः अग्रे कथयति स्त्यः प्रपूर्वस्य इति सम्प्रसारणम्, एतेन सूत्रेण सम्प्रसारणं क्रियते। नाम उपसर्गः अपि अत्र ग्राह्यः। उपसर्गपूर्वकस्य तत्र स्त्यै इति धातोः सम्प्रसारणं भवति। अस्माकं सविधे स्थितिः लब्धा वर्तते, प्रस्त्या म, एवं खलु। तर्हि प्रस्त्याम इत्यवस्थायां स्त्या इत्यत्र यः यकारः वर्तते तस्य स्थाने इकारः, ह्रस्व इकारः सम्प्रसारणरूपः भवति। का स्थितिः जायते? प्र स् त् इ आ म। तदनन्तरं किं कर्तव्यं तद् कथयति व्याख्याता। सम्प्रसारणाच्च इति पूर्वरूपम्। एतेन सूत्रेण तत्र सम्प्रसारणवर्णः यः इ वर्तते, ततः च परतः यः आ वर्तते इत्यनयोः द्वयोः पूर्वरूपं भवति। अर्थात् तत्र इ रूपम् एव भवति। तर्हि का स्थितिः जायते? प्र स् त् इ, प्रस्ति म। सम्यक्। तदनन्तरं कथयति हलः इति दीर्घः। एतेन दीर्घः भवति हलः इत्यनेन सूत्रेण। नाम इकारः यः वर्तते तस्य स्थाने दीर्घः ईकारः आगच्छति। प्रस्तीम इति रूपं सिद्धं इति शब्दः सिद्धः भवति क्तान्तः। तत्र कथयति क्यजादिपूर्ववत्, अर्थात् प्रस्तीमम् इच्छति इत्यस्मिन् अर्थे प्रस्तीम इति शब्दात् तत्र क्यच् प्रत्ययः, तस्य य इति अवशिष्यते। प्रस्तीम य। सम्यक्। तस्य च आम्, क्यचि परतः दीर्घः, क्यचि परतः ईत्वं भवति। मकारोत्तरवर्ती यः ईकारः वर्तते प्रस्तीमीय, प्रस्तीमीय इत्यस्य स्नाद्यन्ताधातवः इत्यनेन धातुसंज्ञा भवति। कर्तरि क्विप्, प्रस्तीमीय क्विप्। ततः अल्लोपयलोपौ प्रस्ती क्विप्, क्विपः सर्वलोपः भवति। प्रस्ती इति मूलशब्दः अत्र सिद्धः भवति। ईकारान्तः, दीर्घ ईकारान्तः। सम्यक्। तत्र अग्रे कथयति सखी शब्दवत् रूपाणि। यथा अस्माभिः दीर्घ ईकारान्तस्य सखी इत्यस्य शब्दस्य रूपाणि साधितानि खलु, तद्वद् एव अत्रापि रूपाणि भवन्ति। प्रस्तीमिः, प्रस्तीम्यौ, प्रस्तीम्यः, हे प्रस्तीमीः, हे प्रस्तीम्यौ, हे प्रस्तीम्यः। द्वितीया प्रस्तीम्यं, प्रस्तीम्यौ, प्रस्तीम्यः। तृतीया प्रस्तीम्य, प्रस्तीम्याभ्यां, प्रस्तीमिभिः। चतुर्थी प्रस्तीम्ये, प्रस्तीम्य, प्रस्तीमीभ्यां, प्रस्तीमीभ्यः। पञ्चमी नैव, आं चतुर्थी उक्ता खलु, पञ्चमी प्रस्तीम्यौ, प्रस्तीम्युः। अत्र विशेषः वक्ष्यते व्याख्यात्रा। प्रस्तीम्युः, प्रस्तीमीभ्यां, प्रस्तीमीभ्यः। षष्ठी प्रस्तीम्युः, प्रस्तीम्योः, प्रस्तीम्यां। सप्तमी प्रस्तीमी, प्रस्तीम्योः, प्रस्तीमीषु। इत्येवं रीत्या तत्र रूपाणि अस्य सखीशब्दवत् भवन्ति। तानि च अस्माभिः साधितानि एव, परन्तु पञ्चम्यां षष्ठ्यां च कश्चन विशेषः अत्र वक्ष्यते। अपि च तेनैव लूनी अपि च तत्र क्षामी इत्यनयोः अपि षष्ठ्यां युगपद्विशेषः, पञ्चम्यां षष्ठ्यां च युगपद्विशेषः अग्रे अधुना उच्यमानः वर्तते। तत्र लूनी, क्षामी, प्रस्तीमी इत्यनयोः षष्ठ्यां पञ्चम्यां षष्ठ्यां च विशेषः युगपत् उच्यमानः वर्तते। कथयति अग्रे व्याख्याता, तत्र इङ्गितं करोति। ङसिङसोर्यणिति मूले पश्यामः। तत्र कथयति येषां ङसिङसोः यण्,
नाम लूनी, क्षामी, प्रस्तीमि, एतेभ्यः शब्देभ्यः ङसि अथवा ङस् इति प्रत्ययः अस्ति चेत् तयोः उभयोरपि अस् इति अवशिष्यते। यण् इति प्रत्ययः भवति, क्षन्तव्यः, ङसि प्रत्यये परतः अथवा ङस् प्रत्यये परतः यणं भवति। सम्यक्। तर्हि का स्थितिः जायते सर्वत्र? लून्यस्, क्षाम्यस्, प्रस्तीम्यस्। यणचकेन एरनेकाचो संयोगपूर्वस्य इत्यनेन, एवं खलु? इत्यनेन इति शेषः इति कथयति। अग्रे कथयति, मत्वमत्वयोः असिद्धत्वात् ख्यत्यात् परस्य इति उत्वम्। सम्यक्। नाम तत्र नत्वविधायकं सूत्रं यथा ल्वादिभ्यः, लूनि इत्यत्र ल्वादिभ्यः, तत्र च मत्वविधायकं सूत्रं क्षायोमः इति। सम्यक्। किञ्च प्रस्त्योन्यतरस्याम् इति अपि। एते तत्र त्रिपाद्याम् अन्तर्भवन्ति। सम्यक्। अतः कथयति, तयोः असिद्धत्वात्, नाम नत्वमत्वयोः असिद्धत्वात्, कस्य दृष्टौ असिद्धत्वं भवति इति चेत् ख्यत्यात् परस्य इति। तत्र ख्यत्यात् परस्य इति तु सपादसप्ताध्यायी वर्तते, षष्ठाध्यायस्थः सः विषयः भवति। अतः तस्य दृष्टौ तु न नत्वम् अस्ति न च तत्र मत्वम् अस्ति। नकारादेशः पिक्तप्रत्ययस्य न विहितः वर्तते, अपि च तत्र मकारादेशः पिक्तप्रत्ययस्य न विहितः वर्तते। यतः एते सर्वेपि विधयः ल्वादिभ्यश्च तत्र च क्षायोमः, प्रस्त्योन्यतरस्याम्, एते त्रयोपि विधयः त्रिपादिस्थाः भवन्ति। अतः सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा। अतः तस्य दृष्टौ कथम् इमानि रूपाणि वर्तन्ते, का स्थितिः वर्तते यणः अनन्तरं लूत्यस्, क्षात्यस्, प्रस्तीत्यस् इति तकारयुक्तः ति इति उक्तः, नाम ति इत्येतदनन्तरं यणः तत्र जातः वर्तते। इत्येतामेव स्थितिं पश्यति एषः, इदं सूत्रं। किं? ख्यत्यात् परस्य। अतः एतेन तत्र नत्वं मत्वं वा न दृश्यते इति कृत्वा उत्वं विधीयते। यथा सख्युः इत्यत्र विहितम् उत्वं, तद्वत्। तर्हि तत्र लूत्युस्, क्षात्युस्, प्रस्तीत्युस् इत्यस्यां स्थितौ तत्र सस्यऋत्वविसर्गे सति तत्र लून्युः, क्षाम्युः, प्रस्तीम्युः इत्यादीनि रूपाणि सिद्ध्यन्ति। एवं खलु? यतः तकारस्य नकारस्तु अस्माकं दृष्टौ तु अस्ति, शास्त्रस्य दृष्टौ नास्ति। अतः शास्त्रम् अर्थात् ख्यत्यात् परस्य इति आगत्य तत्र उत्वं करोत्येव। तस्य दृष्टौ तत्र तकारः एव अस्ति, परन्तु वयं तु त्रिपादिमपि जानीमः। अतः अस्माभिस्तु तत्र नत्वं मत्वं च कृतं वर्तते। लून्युस् इत्यत्र, लूनि इत्यत्र नत्वं कृतं वर्तते, क्षाम्युः प्रस्तीम्युः इत्यत्र च मत्वं कृतं वर्तते। तच्च अस्माकं दृष्टौ सिद्धम् एव वर्तते। तस्य सिद्धत्वम् अस्त्येव इति कृत्वा तत्र उत्वं, नाम अस्माकं दृष्टे नत्वं मत्वं तत्र अस्ति एव। अतः लून्युः, क्षाम्युः, प्रस्तीम्युः इत्यादीनि रूपाणि तत्र सिद्ध्यन्त्येव। समीचीनम्। इति कश्चन विशेषः अत्र एषु प्रयोगेषु भवति। इदानीम् अग्रे कः शब्दः ईकारान्तेषु अस्ति उच्यमानः तत् पश्यामः। व्याख्याता तत्र इङ्गितं करोति।
शुष्कीयतेः इति मूले पश्यन्तु। शुष्कीयतेः क्विपु इति। शुष्कीः कथयति व्याख्याता अग्रे। इक्ष्तिपौ धातुनिर्देशे इति ष्टिपानिर्देशोऽयं नाम शुष्कीय इति यः नामधातुः वर्तते तस्य प्रकृते धातोः निर्देशः स्तिप इति कृत् प्रत्ययद्वारा कृतः वर्तते। यद्यपि इदं वार्तिकं मूले अस्माभिः एतावता न पठितं वर्तते, परन्तु एत्येधत्यूठसु इत्यादि सूत्रपठनवेलायाम् अस्माभिः अस्य चर्चा कृता आसीत् यत् धातूनां निर्देशार्थं सूत्रकारेण इकप्रत्ययः तत्र ष्टिप् प्रत्ययः वा स्वीक्रियते। तत्र प्रयोजनानि विविधानि वर्तन्ते। तानि च प्रयोजनानि अस्माभिः गच्छता कालेन अवगतानि भविष्यन्ति। स्थिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च यत्रैकाचग्रहणं च पञ्चैतानि नयं लुकि इत्यादीनि प्रयोजनानि वयम् अग्रे पठिष्यामः इति सद्यः मम स्मृतम्। एतादृशानि अन्यानि अपि बहूनि प्रयोजनानि तत्र स्थिपा धातूनां निर्देशार्थम् इका च धातूनां निर्देशार्थं वर्तन्ते। अस्तु, तत्सर्वं गच्छता कालेन अनुपदमेव स्फुटीभविष्यति। भवतु नाम कथयति अग्रे। शुष् धातोः क्तप्रत्ययः शुष् ता क्तप्रत्ययः सति शुष्कः इति रूपं सिद्धं भवति। कुतः कथयति अग्रे। शुषः कः इति एकं सूत्रमेव अग्रे पठिष्यते अस्माभिः कृत्सु। इति कत्वं नाम तप्रत्ययस्य यः तकारः वर्तते, क्तप्रत्ययस्य यः तकारः वर्तते तस्य स्थाने एतेन सूत्रेण ककारादेशः भवति। यथा पूर्वम् अस्माभिः क्वचित् नकारादेशः पठितः, क्वचित् मकारादेशः पठितः, एतेन तावत् ककारादेशः भवति। समीचीनम्। अतः तत्र शुष्क शुष्क इति सिद्धं भवति रूपम्। अग्रे कथयति। शुष्कमात्मनः इच्छति इत्यर्थे क्यजन्तात् शुष्कीयधातोः क्यजन्तात् शुष्कीयधातुः इति सिद्धः भवति। शुष्कय क्यचिचैतन्येन ईत्वं भवति। शुष्कीय कथयति क्विपि नाम कर्तरिक्विप् भवति। तस्य क्विपि परतः अल्लोपयलोपौ भवतः शुष्की इति रूपम् इति शब्दः सिद्धः भवति। तस्य प्रथमपुरुषस्य एकवचने शुष्कीः इति रूपं भवति। सम्यक्। कथयति अग्रे। अन्यं दत्त्वान्न सुलोपः सखी सुतीत्यादि शब्दवत् शुष्की शब्दः सुती इत्यादयः ये शब्दाः अस्माभिः साधिताः तद्वत् अत्र शब्दरूपाणि भवन्ति इति भावः। सम्यक्। अग्रे कथयति। तत्र शुष्कियौ इत्यादि प्रथमविभक्तौ कानि रूपाणि तर्हि भवन्ति। शुष्कीः, शुष्कियौ, शुष्कियः। तत्र कथयति संयोगपूर्वत्वान्नयण् मूले दत्तमस्ति खलु रूपं किं शुष्कियौ शुष्कियः। पक्वीः इत्यपि अग्रे साधयिष्यते, तद्विषये अपि वक्ष्यते। तर्हि तत्र संयोगपूर्वत्वं वर्तते ईकारस्य। अतः एरनेकाचो संयोगपूर्वस्य इत्यनेन अत्र यण न भवति, अपि तु अचिष्णुधातुभ्रुवाङ्योर्यङ् इत्यनेन सूत्रेण तत्र इयङादेशः एव भवति। शुष्क इय औ शुष्कियौ इति रूपं तत्र सिद्धं भवति। सम्यक्। बहुवचने अपि इयङादेशः एव भवति। शुष्कियः इति रूपं सिद्धं भवति। तदेव कथयनस्ति अग्रे। किन्तु इयङि विशेष इति भावः। सम्यक्। एवमेव मूले
पक्वीः इत्यपि रूपं दत्तं वर्तते। तद्विषये पश्चात् चर्चां कुर्मः। आदौ तत्र शुष्की इत्यस्य रूपाणि पश्यामः। अपि च तत्र अन्योपि सिद्धान्तः उक्तः मूले। ङसिङसोः शुष्कीय इति व्याख्याता कथयति न च कत्वस्य असिद्धत्वात्, नाम ङसिङसोः तत्र शुष्कीय इति रूपं भवति इति भावः। सम्यक्। नाम तत्रापि इयङादेशः भवति ङसि परतः अपि, पञ्चम्यां षष्ठ्यां च शुष्की अस्, तत्र इयङादेशे शुष्कीय अस् शुष्कीयस्, ततः सस्य ऋत्वविसर्गे सति शुष्कीयः इति रूपं सिद्धं भवति। सम्यक्। अग्रे कथ्यते न च कत्वस्य असिद्धत्वात् ख्यत्यात् परत्वात् उत्वं शङ्क्यम् इति। एवं खलु। नाम प्रकृते यथा पूर्वमस्माभिः नत्वस्य मत्वस्य असिद्धत्वम् उक्तं, तद्वत् प्रकृते अपि कत्वस्य असिद्धत्वात् ख्यत्यात् परत्वात् उत्वं शङ्क्यं। नाम ख्यत्यात् परत्वमेव अत्र अकारस्य, नाम कृतयणः अकारः अत्र लभ्यते एव, अतः परत्वात् तेन उत्वं भवेत्। अतः अत्रापि तत्र यथा लून्युः क्षाम्युः तद्वत् प्रकृतेपि यणं विधाय शुष्क्युः पक्युः इत्यादीनि रूपाणि भवन्ति इति न शङ्क्यं कथयति। इयादेशे सति कृतयणादेशाभावात् इति भावः। नाम इयादेशः यदि क्रियते तर्हि तु यण एव तत्र न भवति। यण च तत्र न प्राप्यते। केन? एरनेकाचो संयोगपूर्वस्य यथा संयोगपूर्वकत्वं वर्तते। यण भवति चेदेव तत्र ख्यत्यात् परस्य इत्यस्य अवसरः खलु। यण एव नास्ति, यणश्च योग्यता नास्ति। संयोगपूर्वकत्वम् ईवर्णस्य वर्तते, शुष्की पक्वी इति उभयत्रापि प्रयोगे। अतः प्रकृते तत्र यः ख्यत्यात् परस्य इति वर्तते विधिः, सः न प्रवर्तते। सम्यक्। एवं तर्हि पञ्चम्यां षष्ठ्यां च कश्चन विशेषः उक्तः। अन्यानि च रूपाणि अत्र अस्माभिः एकवारम् आवर्तयितुं शक्यन्ते। शुष्कीः शुष्कियौ शुष्कीयः इति प्रथमा, हे शुष्कीः हे शुष्कियौ हे शुष्कीयः इति इति सम्बोधनं, शुष्कीयं शुष्कियौ शुष्कीयः इति द्वितीया, शुष्किया शुष्कीभ्यां शुष्कीभिः इति तृतीया चतुर्थी, शुष्कीये शुष्कीभ्यां शुष्कीभ्यः इति चतुर्थी पञ्चमी, शुष्कीयः शुष्कीभ्यां शुष्कीभ्यः षष्ठी, शुष्कीयः शुष्कियोः शुष्कियां सप्तमी, शुष्की शुष्कियोः शुष्कीषु इत्येवं रीत्या रूपाणि तत्र भवन्ति। ततश्च पक्वी शब्दविषये अपि एवमेव रूपाणि भवन्ति। पक्वीः पक्वीयौ पक्वीयः कथं विग्रहः? पक्वम् आत्मनः इच्छति यः सः पक्वीः भवति। सम्यक्। सम्बोधने हे पक्वीः हे पक्वीयौ हे पक्वीयः। ततः द्वितीया पक्वीयं पक्वीयौ पक्वीयः, पक्वीया पक्वीभ्यां पक्वीभिः, पक्वीये पक्वीभ्यां पक्वीभ्यः, पक्वीयः पक्वीभ्यां पक्वीभ्यः, पक्वीयः पक्वीयोः पक्वीयाम् इयं सर्वत्र अजादौ परतः, पक्वी पक्वीयोः पक्वीषु इत्येवं रीत्या रूपाणि पक्वीशब्दस्यापि अत्र अवगन्तव्यानि। समीचीनम्। कथयति अग्रे व्याख्याता इति ईदन्तप्रकरणम्, अर्थात् दीर्घ ईकारान्तपुल्लिङ्गप्रकरणम् अजन्तपुल्लिङ्गप्रकरणे एतावता सम्पन्नम् इति भावः। सम्यक्। एवञ्च ईकारान्तपुल्लिङ्गेषु यावानपि विशेषः आसीत् सः सर्वोऽपि अत्र उक्तः अभूत्। मूलेऽपि उक्तम् इति ईदन्ताः। सम्यक्। तर्हि अस्माभिः अकारान्ताः आकारान्ताः ह्रस्व इकारान्ताः दीर्घ ईकारान्ताः च एवम् इत्येवं चतुर्विधाः शब्दाः एतावता अजन्तपुल्लिङ्गप्रकरणेषु ज्ञाताः वर्तन्ते। सम्यक्। अग्रे कथयति व्याख्याता अथ उदन्ता निरूप्यन्ते। इदानीम् अग्रिमः क्रमः तदेव प्रत्याहारसूत्रं
सूत्रक्रमानुसारेण एव शब्दाः प्रत्याहार सूत्रवर्णक्रमानुसारमेव अत्र शब्दाः व्याख्यायमानाः सन्ति इति उक्तमेव। अतः अग्रे कथयन्नस्ति, अथ उदन्ताः निरूप्यन्ते, नाम उकारान्ताः वर्तन्ते ये शब्दाः, तेषां निरूपणम् अधुना अग्रे क्रियते इति भावः। सम्यक् कथयति। शम्भुर्हरिवत् इति। शम्भुशब्दः हरिशब्दवत् संसाध्यः साधनीयः इति तत्र उच्यमानं वर्तते। कथयति अग्रे, तत्र पूर्वसवर्णदीर्घः ऊकारः। एवं खलु, तत्र तु पूर्वसवर्णदीर्घे सति ईकारः भवति स्म इत्येवं किल। द्विवचने प्रथमपुरुषस्य एकवचने तु किं रूपम् अत्र? शम्भुः। शम्भुः इत्यस्मात् शब्दात् सुप्रत्ययः सस्य ऋत्वे विसर्गे सति शम्भुः इति रूपं तत्र सिद्धं भवति। समीचीनं। द्विवचने बहुवचने च नैव, द्विवचने कथयन्नस्ति, नाम पूर्वसवर्णदीर्घः ऊकारः भवति इति। एवं खलु, यत्र यत्र पूर्वसवर्णदीर्घस्य अवकाशः वर्तते तत्र ऊकारः भवति। हरिशब्दे तु दीर्घः ईकारः भवति द्विवचने। हरि औ हरि, प्रकृते तु शम्भु औ शम्भू इति भविष्यति। गुणस्तु ओकारः। तत्र बहुवचने तत्र यथा हरि अस् इत्यत्र इकारस्य ए इति गुणः भवति स्म। प्रकृते तु उकारः अस्ति, अतः तस्य स्थाने ओ इति गुणवर्णः भवति। सम्यक्। अतः तत्र शम्भो अस्, तदनन्तरम् अव कथयति अग्रे, अव इत्यादयः विशेषास्तु आन्तरतम्यात् सङ्गताः इति भावः। अतः तत्र ओ इत्यस्य स्थाने अव इति आदेशः एव तत्र भवति। कुतः? आन्तरतम्यात्, स्थानसाम्यात्। सम्यक्। अतः तत्र एतादृशः व्यत्यासः, वर्णगतः व्यत्यासः एव तत्र शम्भुशब्दविषये वर्तते। अन्यथा रूपाणां साधनाय यानि सूत्राणि हरिशब्दे अस्माभिः प्रयुक्तानि, तान्येव सर्वाणि अपि सूत्राणि अत्रापि प्रयुज्यन्ते इति भावः। तर्हि स्मरामः सकृत्। प्रथम शम्भुः, शम्भू, शम्भवः। द्विवचने पूर्वसवर्णदीर्घः जातः अस्ति, बहुवचने गुणः जातः वर्तते। जसि च इत्यनेन जसि परतः गुणः जातः वर्तते, ततश्च तस्य अवादेशः जातः वर्तते, शम्भवः इति रूपं सिद्धं वर्तते। द्वितीया विभक्तेः एकवचने शम्भुम्, अमि पूर्वः इत्यनेन पूर्वरूपं भवति, शम्भुम् इति रूपं सिद्धं भवति। द्विवचने तु पूर्ववत् शम्भु इति रूपं भवति, बहुवचने तु शम्भु शस्, शम्भु अस् इत्यवस्थायां पूर्वसवर्णदीर्घः भवति, शम्भूस्। ततः तस्मात् छसो नः पुंसि इत्यनेन शम्भून् इति हरीन् इतिवत् रूपं सिद्धं भवति। तृतीया विभक्तेः एकवचने तत्र टा प्रत्ययः भवति, तस्य आङ्नास्त्रियाम् इत्यनेन सूत्रेण न इति आदेशः भवति, यतः अस्य घिसंज्ञा अस्त्येव। तत्र शेषोऽघ्यसगि इत्यत्र उकारान्तस्यापि परिगणनं कृतं वर्तते इति कृत्वा, अतः शम्भुना इति हरिणा इतिवत् रूपं लभ्यते। प्रकृते तु णत्वाय तत्र अवसरः नाम निमित्तं नास्ति इति कृत्वा नकारः तथैव तिष्ठति। यदि तु गुरुशब्दः स्वीकृतः तर्हि तु गुरुणा इति रूपं तत्र वक्तव्यं, णत्वयुक्तं। द्विवचने हरिभ्याम् इतिवत् शम्भुभ्यां, बहुवचने हरिभिः इतिवत् शम्भुभिः इति रूपं भवति। चतुर्थी विभक्तेः एकवचने शम्भवे इति रूपं भवति। तत्र घेर्ङिति इत्यनेन सूत्रेण ङिति परतः शम्भु इत्यत्र विद्यमानस्य उकारस्य ओत्वं भवति।
गुणः भवति शम्भो ए। तदनन्तरम् ओकारस्य अवादेशः भवति शम्भव ए शम्भवे इति रूपं सिद्धं भवति। द्विवचने शम्भुभ्यां, बहुवचने च शम्भुभ्यः इति रूपं तत्र चतुर्थ्यां सिद्ध्यति। पञ्चम्यां षष्ठीविभक्तेः एकवचने तत्र शम्भोः इति रूपं भवति। तत्र शम्भु अस् इत्यवस्थायां तदेव ङसिङ्गसोश्च आदौ तत्र घेन इत्यनेन गुणः भवति शम्भो अस्। ततः पूर्वरूपम् ओकारस्य अकारस्य च भवति शम्भोस्। सस्य ऋत्विसर्गे सति शम्भोः इति रूपं पञ्चम्यां सिद्धं भवति। भ्यामि शम्भुभ्यां भ्यसि शम्भुभ्यः। ङस् प्रत्यये परतः शम्भोः इति पञ्चमीवदेव रूपम्। ओसि शम्भोः इति रूपं तत्र भवति। शम्भु ओस् यण् भवति शम्भोस्। सस्य ऋत्विसर्गे सति शम्भोः इति रूपं सिद्धं भवति। बहुवचने नामि इत्यनेन दीर्घः भवति शम्भूनां हरीणाम् इति सूत्रवत् रूपं भवति। नुडागमः च अत्र भवति ह्रस्वनद्यापः नुट् इत्यनेन। सप्तमी विभक्तेः एकवचने शम्भौ हरौ इतिवत् शम्भौ इति भवति। तत्र अच्चघेः इत्यनेन नैव अच्चघेः सत्यं हरौ इत्यत्र तु अस्माभिः हरिशब्दात् ङि प्रत्यये परतः अच्चघेः इत्यनेन सूत्रेण तत्र यः ङि प्रत्ययः तस्य स्थाने औत् इति आदेशः कृतः। हरि इत्यत्र च इकारस्य अस्माभिः अकारादेशः कृतः। तदनन्तरं वृद्धिः कृता, परन्तु प्रकृते तु इकारः नास्ति। अतः एवं तत्र उच्यते आम् सत्यम् उकारः अस्ति चेदपि तस्य अकारः भविष्यति। अतः अच्चघेः इत्यनेन किमुच्यते इदुद्भ्याम् उत्तरस्य ङेः ओत् स्यात्। घेः अन्तादेशश्चाकारः। घिसंज्ञकः कः अत्र वर्तते शम्भु इति शब्दः वर्तते। अतः घिसंज्ञकस्य अन्त्यस्य उकारस्य स्थाने अकारः विधीयते। एतेन इकारान्तस्य एव इकारस्य स्थाने अकारादेशः विधीयते इति नास्ति। उकारान्तः यः शम्भुशब्दः वर्तते तस्य उकारस्य स्थाने अपि तत्र अकारः इति आदेशः भवति। अतः शम्भ औ इत्यवस्थायां ततः वृद्धिः भवति शम्भौ इति रूपं सिद्धं भवति। ततः द्विवचने शम्भोः इति षष्ठीवत् रूपं। बहुवचने तु शम्भुषु सुप्रत्ययः भवति। आदेशप्रत्ययोः इत्यनेन सूत्रेण सकारस्य स्थाने तत्र नाम सुप् प्रत्ययः भवति तस्य सु अवशिष्यते तस्य सकारस्य षत्वं भवति। शम्भुषु इति रूपं तत्र सिद्धं भवति। सम्बोधने तु तत्र यथा हे हरे इति रूपं साधयामः तद्वत् प्रकृतेपि ह्रस्वस्य गुणः इत्यनेन ह्रस्वः भवति। क्षन्तव्यः गुणः भवति। शम्भोसु ततः परतः एङ्ह्रस्वात् सम्बुद्धेः इत्यनेन सूत्रेण सम्बुद्धिसमुन्नकस्य सु इत्यस्य लोपः भवति। हे शम्भो इति रूपं भवति। द्विवचने हे शम्भू, बहुवचने च हे शम्भवः इति इमानि रूपाणि अत्र ज्ञातव्यानि। एतेन शम्भुशब्दव्याजेन तत्र हरिशब्दनिरूपणावसरे या प्रक्रिया पठिता सा तस्याः अपि अत्र स्मरणम् अभूत्। अग्रे च अस्माभिः इदं तत्र तस्याः प्रक्रियायाः अग्रेपि प्रकरणे तत्र अपेक्षा भविष्यत्येव। अतः स्मरणेन तस्याः इतोपि अस्माकं बुद्धौ दार्ढ्येन उपस्थितिः सञ्जाता। सम्यक् व्याख्याता नैव ग्रन्थकारः अग्रे किं कथयति इति चेत् एवं विष्णुवायुभान्वादयः इति। यथा शम्भुशब्दः सिद्ध्यति तद्वदेव विष्णु इति पुल्लिङ्गे, वायु इति पुल्लिङ्गे, भानु इति पुल्लिङ्गे इत्यादयः शब्दाः अपि सिद्ध्यन्ति। एवमेव तत्र गुरु इत्यादयः शब्दाः अन्ये अपि विशेष्यनिघ्नाः ये भवन्ति उकारान्तः गुरुलघु इत्यादयः तेऽपि पुल्लिङ्गे विशेष्यनिघ्नाः विशेष्यनिघ्नत्वेन नाम विशेष्यानुसारत्वेन पुल्लिङ्गे यदि प्राप्ताः वर्तन्ते तर्हि तेषामपि एवं रीत्यैव नाम शम्भुशब्दवदेव उदाहरणानि
अस्माभिः ज्ञेयानि रूपाणि ज्ञेयानि इति भावः। समीचीनम् इति सामान्येन उकारान्तपुल्लिङ्गशब्देषु विशेषः भवति, परन्तु अतीव बुद्धिकौशलेन चातुर्येण च उत्तमम् अवसरं मत्वा तत्र उकारान्तशब्दव्याजेन ऋकारान्तानां शब्दानामपि व्यवस्थां, महतीं व्यवस्थां बोधयन् अस्ति। यद्यपि न वयं ऋकारान्तान् शब्दान् पठन्तः स्मः वयम् उकारान्तपुल्लिङ्गशब्दान् एव, परन्तु तत्र कश्चन प्रसङ्गः तादृशः उपस्थितः वर्तते येन तस्य विशिष्टस्य उकारान्तशब्दस्य अवगमनाय अथवा तस्य विशिष्टायाः व्यवस्थायाः अवगमनाय ऋकारान्तानां शब्दानामपि व्यवस्था अस्माभिः अत्र आनुषङ्गिकतया ज्ञेया भवति। तच्च कथं तद् अनुपदमेव भवन्तः स्पष्टीकरिष्यन्ति। कथयति अग्रे। व्याख्यातारं पश्यन्तु। वस्तुतः क्रोष्टु इति शब्दः उकारान्तः यः भवति शृगालार्थे, तस्य विषये अस्माभिः इदानीम् अग्रे पठनीयं वर्तते। महती च काचित् व्यवस्था ऋकारान्तशब्दानामपि अत्र ज्ञाता भविष्यति। व्याख्यातारम् अनुसरामः। कृश आह्वाने रोदने च इति कश्चन धातुः, स च अनयोः अर्थयोः भवति। आह्वानार्थे रोदनार्थे वा। सम्यक्। कथयति इति धातोः सितनिगमि समी सच्य विधायं कृषिभ्यस्त्वम् इति औणादिसूत्रं वर्तते। कथयति इति तुन् प्रत्यये। कः प्रत्ययः भवति? तुन् इति प्रत्ययः भवति। कस्मात् धातोः? कृष् धातोः। का स्थितिः जायते? कृष् तु। ततः कथयति अग्रे व्रश्च भ्रश्च सृजमृज यजराजभ्राजच्छशांशः इत्येकं सूत्रं कथयति इति स्यस्य षकारे, नाम कृषि इत्यत्र यः षकारः वर्तते तस्य स्थाने षकारादेशः भवति। का स्थितिः जायते? तत्र कृष् तु, तुन् प्रत्ययस्य तु इति अवशिष्टः खलु। कथयति अग्रे ष्टुत्वेन टकारे च, ष्टुनाष्टुः इत्यनेन सूत्रेण स्तु इत्यत्र यः तकारः तस्य स्थाने टकारः भवति। एवं खलु। कथयति टकारे च क्रोष्टुशब्दः तत्र सिद्धः भवति। एवं खलु। अग्रे कथयति कृषधातोः कर्तरि त्रिचि तु क्रोष्टृशब्दः। एवं खलु। क्रोष्टुशब्दः औणादिक तुन् प्रत्ययान्तः एकः साधितः। अपरः एकः शब्दः वर्तते क्रोष्टृ ऋकारान्तः शब्दः, ऋवर्णान्तः शब्दः। तद्विषये कथयन् अस्ति। कृषधातोः नाम धातुः स एव, रोदनार्थे आह्वानार्थे वा। कर्तरि त्रिचि, अणुल् त्रिचौ इत्यनेन सूत्रेण कर्तरि त्रिच प्रत्ययः यदि क्रियते का स्थितिः जायते? क्रोशतृ। कथयति त्रिचि तु क्रोष्टृशब्दः। कथं? कृषतृ इति भवति। तत्र कृष इत्यत्र यः उकारः वर्तते, लघुपदः अयं धातुः, तस्य उकारः यः वर्तते तस्य पुगन्तलघुपदस्य चित्रेण गुणः भवति। क्रोशतृ इति स्थितिः जायते।
क्रोशतृ इत्यवस्थायां ततः तदेव व्रश्चभ्रश्च इत्यादिसूत्रेण शकारस्य मूर्धन्यादेशः क्रोशतृ। ततः तृचः यः तकारः तस्य तत्र ष्टुत्वेन टकारः भवति। क्रोशट्र क्रोष्ट्र इति शब्दः सिद्धः भवति। कथयति अग्रे द्वावपि शृगालवाचिनम्। अत्र अवधानं कर्तव्यम्। क्रोष्टु इति शब्दः त्वन् प्रत्ययान्तः उकारान्तः यः तस्यापि अर्थः शृगालः इति। क्रोष्ट्र इति शब्दः यः ऋवर्णान्तः त्रिच प्रत्ययान्तः सोऽपि शृगालवाची भवति। एवं खलु। अग्रे कथयति तयोः अविशेषेण सर्वत्र प्रयोगे प्राप्ते विशेषं दर्शयितुमाह इति। तत्र तयोः अविशेषेण नाम विशेषराहित्यत्वेन एवं खलु सर्वत्रापि तत्र प्रयोगः सम्प्राप्तः वर्तते। नाम तत्र सर्वत्रापि ऋकारान्तत्वेन प्रयोगः न भवति, सर्वत्र च उकारान्तत्वेन प्रयोगः न भवति। अस्य यदि भवतां पुरतः रूपचन्द्रिका वा अथवा कदाचित् क्रोष्ठशब्दस्य विषये यत् रूपाणि यदि चिन्तितानि स्युः तर्हि आदौ रूपाणाम् एव एकवारम् अत्र आवर्तनं भवतु, तदनन्तरं वयम् अग्रे अत्र सिद्धान्ते प्रविशामः। एतां पङ्क्तिं च पुनः द्रक्ष्यामः कां तयोः अविशेषेण सर्वत्र इत्यादि व्याख्यायां। कथमत्र प्रथमा भवति क्रोष्टा क्रोष्टारौ क्रोष्टारः, द्वितीया क्रोष्टारं क्रोष्टारौ बहुवचने तत्र क्रोष्ट्रुन् इति पितृशब्दवत् पितॄन् इति न भवति, परन्तु उकारान्ततया पाठः भवति। उकारान्त शम्भून् इतिवत् क्रोष्टून् इति भवति। तर्हि पश्यन्तु प्रथमपञ्चरूपाणि ऋकारान्तत्वेन व्यवह्रियन्ते। एवं खलु। बहुवचने द्वितीया बहुवचने उकारान्ततया क्रोष्टून् इति रूपं। सम्यक्। तृतीया एकवचने ऋकारान्तोऽपि व्यवह्रियते उकारान्तोऽपि व्यवह्रियते। ऋकारान्तश्चेत् क्रोष्टा, उकारान्तश्चेत् क्रोष्टुना। द्विवचने केवल उकारान्तत्वेन व्यवह्रियते क्रोष्टुभ्यां, बहुवचने क्रोष्टुभिः। तृतीया चतुर्थी विभक्तेः एकवचने ऋकारान्तत्वेनापि उकारान्तत्वेनापि प्रयोगः भवति। कथं क्रोष्ट्रे क्रोष्टवे, पित्रे इतिवत्, अपि च भानवे इतिवत्। द्विवचने केवल उकारान्तत्वेन एव प्रयोगः क्रोष्टुभ्यां बहुवचने च क्रोष्टुभ्यः इति पूर्ववत्। पुनः आगच्छन्तु पञ्चमीं प्रति। तत्रापि उभयथा ऋकारान्तत्वेनापि उकारान्तत्वेनापि प्रयोगः। ऋकारान्तत्वेन चेत् क्रोष्टुः, उकारान्तत्वेन चेत् भानोः शम्भोः इतिवत् क्रोष्टोः इति रूपम्। पञ्चमी द्विवचने क्रोष्टुभ्यां, बहुवचने क्रोष्टुभ्यः इति पूर्ववत्, केवल उकारान्तत्वेन एव द्विवचने बहुवचने च रूपं भवति। षष्ठ्यां पञ्चमीवत् रूपद्वयं क्रोष्टुः क्रोष्टोः। पुनः सप्तम्यां षष्ठी द्विवचने पुनः द्विविधरूपाणि। ऋकारान्तत्वेन पित्रोः इतिवत् क्रोष्ट्रोः, उकारान्तत्वेन शम्भुवोः इतिवत् क्रोष्ट्वोः इति रूपं भवति। बहुवचने तु उकारान्तवदेव क्रोष्टूनाम् इत्येव रूपं भवति। पुनः सप्तमीविभक्तेः एकवचने रूपद्वयं भवति। कथं तद् ऋकारान्तपक्षे पितरि इतिवत् क्रोष्टरि, उकारान्तत्वपक्षे शम्भौ इतिवत् क्रोष्टौ। द्विवचने पूर्ववत् क्रोष्ट्रोः क्रोष्ट्वोः इति रूपद्वयं, बहुवचने तु केवलमेकमेव रूपम् उकारान्ततया क्रोष्टुषु इति। सम्बोधने तावत् शम्भुवत् एव रूपाणि अत्र
नैव नैव आं सम्बोधने तावत् तदेव यतः ऋकारान्तस्य रूपाणि भवन्ति। तत्र सम्बोधने अपि महान् विशेषः अस्ति, तदपि द्रक्ष्यते अस्माभिः। एकवचने सम्बोधने एकवचने तु उकारान्तवदेव रूपं, यथा हे गुरो तद्वत् हे क्रोष्टो। पुनः द्विवचने ऋकारान्तवत् रूपं, हे क्रोष्टारौ। बहुवचने हे क्रोष्टारः। एवं रीत्या सन्ति तत्र रूपाणि क्रोष्टृशब्दस्य अथवा क्रोष्टु इति उकारान्तस्य। अस्माभिः दृष्टं सर्वत्रापि क्रोष्टु उकारान्तशब्दः, क्रोष्टु इति उकारान्तः यः शब्दः वर्तते तस्य सर्वत्रापि रूपाणि न सन्ति। किञ्च दृष्टं ऋकारान्तः यः क्रोष्टृशब्दः वर्तते तस्यापि सर्वत्र, नाम सर्वासु विभक्तिषु सर्वेषु च वचनेषु रूपाणि न सन्ति। क्वचित् ऋकारान्तक्रोष्टृशब्दस्य एव रूपाणि सन्ति, क्वचित् उकारान्तक्रोष्टु इति शब्दस्य एव रूपाणि वर्तन्ते, क्वचित् उभयथापि वर्तते। नाम ऋकारान्तक्रोष्टुशब्दस्यापि वर्तन्ते, क्वचित् अपि वर्तन्ते, अपि च उकारान्तक्रोष्टुशब्दस्यापि रूपाणि तत्र वर्तन्ते। सम्यक्। तर्हि कथं निर्णेतव्यं? किम् अनुशासनम् अत्र? के नियमाः? यत् अत्र अमुक स्थलेष्वेव ऋकारान्तक्रोष्टुशब्दरूपाणि, अमुक स्थलेष्वेव उकारान्तक्रोष्टुशब्दरूपाणि, अमुक स्थलेषु च अन्येषु क्वचित् उभयथापि रूपाणि इति कथं ज्ञातव्यम्? अथवा कथमिदमुच्यते इति चेत् सर्वादौ तु अत्र एकाग्रचेतसा बुद्धौ अवधारणीयं। प्रयोगः तथा वर्तते आदौ, तस्य अन्वाख्यानं व्याकरणेन क्रियमाणं वर्तते। संस्कृतवाङ्मये तत्र क्रोष्टु उकारान्तः यः शब्दः क्रोष्टु इति, सः प्रथमायां विभक्तौ द्वितीयायाः च एकवचने द्विवचने नास्ति, न व्यवह्रियते। क्रोष्टुः, क्रोष्टू, क्रोष्टवः, क्रोष्टुं, क्रोष्टू इत्यादीनि रूपाणि संस्कृतवाङ्मये न सन्त्येव, न व्यवह्रियन्ते। अतः व्यवहाराभावात् अनिष्टानि इमानि रूपाणि। तत्र ऋकारान्तवदेव रूपाणि श्रूयन्ते। क्रोष्टृ इति शब्दः, क्रोष्टा, क्रोष्टारो, क्रोष्टारः, क्रोष्टारं, क्रोष्टारौ इत्येवं रीत्या। पुनः बहुवचने ऋकारान्तवत् क्रोष्टॄन् इति शब्दः न श्रूयते, परन्तु क्रोष्टून् तत्र उकारान्तवत् रूपं श्रूयते। कुतः इदं सर्वमपि? प्रयोगद्वारा एव इदं सर्वमपि अस्माभिः ज्ञेयम्। सम्यक्। प्रयोगश्च भाषाधीनः, वाङ्मयाधीनः। सा च भाषायाः परिपाटी। संस्कृतवाङ्मये क्रोष्टशब्दमादाय तथैव व्यवहारः वर्तते। अतः तञ्च व्यवहारम् अखिलमपि ज्ञातुं समग्रं लौकिकं वैदिकं वा वाङ्मयं दृष्ट्वा इत्थं निर्णयं कृत्वा, इत्थं दृढं निर्णयं कृत्वा, आम् क्रोष्टशब्दः उकारान्तत्वेन अत्र अस्मिन् स्थले व्यवह्रियते, ऋकारान्तत्वेन अस्मिन् अमुकस्थले व्यवह्रियते, अत्र च उभयथापि व्यवह्रियमाणः वर्तते अयं शब्दः, ऋकारान्तत्वेनापि उकारान्तत्वेनापि इत्येवं रीत्या विवेकं सूक्ष्मबुद्ध्या कृत्वा योगबलेन एव कर्तुं शक्नोति, तादृशः भवति ऋषिः। अतः ऋषिणा पाणिनिना अस्माकं कृते तत्र स्पष्टतया सरलतया च अन्वाख्यानसूत्राणि
अस्माकं पुरतः उपस्थाप्य अस्माकं सौकर्यं कृतं यद् भवन्तः पठन्तु मम एतत् सूत्रं, तेन जानन्तु क्रोष्टृ क्रोष्टु इति एतत् शब्दद्वये कः विशेषः वर्तते इति। सम्यक्। तर्हि अस्माभिः किम् इतः अग्रे पठ्यमानम् अस्ति इति चेत् तस्य विषये मया किञ्चित् अत्र भवतां सारल्याय अत्र उक्तम्। अधुना आगच्छन्तु व्याख्यातुः पङ्क्तिं प्रति। सा पङ्क्तिः भवतां नूनमेव स्फुटा भवति। कथयति, तयोः अविशेषेण नाम क्रोष्ठशब्दः च यः अस्माभिः अधुना औणादिकत्वं प्रत्ययान्तत्वेन त्रिच् प्रत्ययान्तत्वेन च साधितः। त्रिच् प्रत्ययस्तु अष्टाध्याय्यां विद्यमानेन णुल्त्रिचौ इत्यनेन विहितः। औणादिकः अपि त्रिच् प्रत्ययः भवति। तद्विषये अग्रे ज्ञास्यते। कथयति, अविशेषण सर्वत्र प्रयोगे प्राप्ते। सर्वत्र नाम सर्वासु विभक्तिषु सर्वेषु च वचनेषु प्रयोगः प्राप्तः, परन्तु नेष्टः सर्वत्र प्रयोगः उभयोः अपि प्राप्ते विशेषं दर्शयितुमाह। नाम विशेषस्तत्र वर्तते, तस्य विशेषस्य दर्शनाय सूत्रम् इदानीम् अत्र सप्तमाध्यायस्थम् अस्ति उच्यमानम्। इतः च आरभ्य महती काचित् यात्रा अग्रे अस्माभिः कर्तव्या वर्तते। विशेषः अत्र ज्ञेयः वर्तते। अतः भवन्तः यद्यपि सर्वमपि विषयम् अवधानेन सावधानतया शृण्वन्ति, परन्तु अत्रापि यथा पूर्वम् अस्माभिः विशेषेण अवधानेन श्रुतं, तद्वद् अत्रापि विशेषस्य अवधानस्य अपेक्षा वर्तते। समीचीनं। सूत्रं भवति त्रिज्वत्क्रोष्टुः इति। सूत्रस्य पदच्छेदः ज्ञेयः। वयं पश्यन्तः स्मः सप्तमाध्यायस्य प्रथमपादस्य 95तमं सूत्रम् इदं भवति। किञ्च भवन्तः स्मरेयुः किञ्चिदत्र पदच्छेदादपि पूर्वं, पदपरिचयादपि पूर्वं स्मारयन्नस्मि। तत्र स्थानेन्तरतमः इति सूत्रपठनवेलायां चतुर्विधम् आन्तर्यं यदस्माभिः पठितं गुणप्रमाणादिभिः, स्थानार्थगुणप्रमाणान्तर्यम् इति प्रमाणान्तर्याणि इति चतुर्विधम् आन्तर्यं यदस्माभिः पठितं, तत्र अर्थकृतान्तर्यपक्षे अस्माभिः तत्र अयं विचारः पूर्वं श्रुतः वर्तते। अतः भवन्तः यदि तत्र सकृत् पठित्वा अत्र पठन्ति अथवा अत्र सम्यक् श्रुत्वा पुनः तत्र गत्वा पठन्ति चेत् तत्रत्यः विचारः अपि पुनः बुद्धौ आवृत्तः भविष्यति, किञ्च तद्विचारगता स्पष्टता चापि अस्माभिः सम्प्राप्ता भविष्यति। समीचीनं भवतु। सूत्रे पदद्वयं वर्तते, त्रिजवत् इति एकं, द्वितीयं च क्रोष्टुः इति च। तत्र त्रिजवत् इति पदम् अव्ययपदं भवति। तस्य विग्रहः त्रिचातुल्यं त्रिजवत् इत्येवं रीत्या विग्रहः उच्यते। तत्र तुल्यार्थे तेन तुल्यं क्रिया इत्याद्यर्थे वतिप्रत्ययः भवति। स च वतिप्रत्ययः तद्धितेषु अस्माभिः पठिष्यते। सम्यक्। अतः वतिप्रत्ययान्तानि शब्दस्वरूपाणि अव्ययानि भवन्ति। सम्यक्। क्रोष्टुः इति प्रथमान्तं भवति। उकारान्तशब्दस्य क्रोष्टु इत्यस्य तुन्प्रत्ययान्तस्य प्रथमाविभक्तेः एकवचनान्तं क्रोष्टुः इति शब्दः इति पदं भवति। सम्यक्। प्रकृते किं किम् अनुवर्तते इति अग्रे व्याख्याता अनुपदमेव वक्ष्यति। किं कथयति व्याख्याता इति चेत् पश्यन्तु। प्रत्ययग्रहणपरिभाषया त्रिच् इति त्रिजन्तं गृह्यते इति। एवं खलु। नाम त्रिजवत् इति पदे त्रिच् प्रत्ययः यः गृहीतः खलु, सः कश्चन प्रत्ययः। एवं किल, णुल्त्रिचौ इत्यादिभिः विधीयते।
अतः प्रत्ययग्रहणे यस्मात् प्रत्ययग्रहणे दन्ताः ग्राह्याः इति वयं जानीमः। अथवा प्रत्ययग्रहणे यस्मात् सः विहितस्तदादेशदन्तस्य ग्रहणं प्रकृतदन्तग्रहणं स्वीकुर्मः। अतः त्रिजन्तमेव अत्र वयं गृह्णीमः। एवं खलु। इतः अग्रे सन्ति अत्र विशेषाः बहवः। अस्माभिः सूत्रस्य केवलपदच्छेदः अद्य कृतः वर्तते। विशेषं तु वयम् अग्रिमे पाठे द्रक्ष्यामः। एवञ्च अद्यतनपाठः तावत् अत्रैव उपसंह्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च प्रकृतप्रकरणस्य अजन्तपुल्लिङ्गम् इत्याख्यस्य अस्माकं क्रमे 80तमः पाठः तत्र सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।